हरिः ॐ ॐ श्रीगुरुभ्यो नमः। नमस्तर्वेभ्यः सर्वेषां हार्दं स्वागतम्। आदौ प्रार्थनया कक्षाम् आरम्भं कुर्मः। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परन्निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ज्ञानं देहि स्मृतिं देहि विद्यां देहि सरस्वती, प्रतिष्ठां कवितां देहि शक्तिं शिष्यप्रबोधिकां। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। धन्यवादः सर्वेभ्यः। श्लोकं पठामः। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः, धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः, धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत। अत्र ध महाप्राण विसर्गस्य सकार धर्मास् महाप्राण कुलङ् अनुस्वारस्य परसवर्ण अत्र कुलङ् महाप्राण महाप्राण। अस्तु, इदानीं पदपरिचयं पदच्छेदं कुर्मः। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः। अत्र धर्मः न वक्तव्यं, धर्माः इति दीर्घमस्ति तदेव वक्तव्यम्। अत्रापि सनातनाः यत्र यत्र दीर्घमस्ति महाप्राणम् अस्ति तदेव वक्तव्यम् अत्र। अनन्तरं धर्मे नष्टे कुलं कृत्स्नं, कृ तकार सकार नकार कृत्स्न कृत्स्नम्, ओके। अधर्मः अभिभवति उत, ओके। इदानीं अन्वयम् एवं भवति। कुलक्षये सनातनाः कुलधर्माः प्रणश्यन्ति, धर्मे नष्टे कृत्स्नम् उत कुलम् अधर्मः अभिभवति इति अन्वयमस्ति। अनन्तरं पदार्थम् एवम् अस्ति। कुलक्षये वंशनाशे, कुल इत्युक्ते वंश, क्षये इत्युक्ते क्षीण इत्युक्ते नाश, कुलक्षये इत्युक्ते कुलनाश अथवा वंशनाश इति भवति। अत्र सनातनाः अत्र प्राचीनः, जानाति किल, सनातनाः इत्युक्ते प्राचीन। कुलधर्माः वंशधर्म, जानाति, कुलवंश धर्म धर्म कुलधर्म। प्रणश्यन्ति तदपि क्षीणति, प्रणश्यन्ति इत्युक्ते कुलक्षये प्रणश्यन्ति क्षीयन्ते इति भवति। धर्म अत्र धर्मे अत्र सनातनधर्मे इति, नष्टे तदपि क्षीणे तदेव भवति। कृत्स्नम् उत अत्र सर्वं, कृत्स्नम् इत्युक्ते सर्वम् इति भवति अत्र। आमेले अनन्तरं कुलम् इत्युक्ते वंशम्, अत्र अधर्मः अनाचारः इति, अधर्म जानाति, अनाचारः। अभिभवति, अभिभवति इत्युक्ते आक्रम्यति इति भवति अत्र। इदानीं तात्पर्यम् एवम् अस्ति। तात्पर्यं स्वजननाशनेन कुलक्षयः सम्भवति। स्वजननाशन, अस्माकं जननाशनेन कुलक्षयः सम्भवति। येन सनातनकुलधर्माः
धर्माणां विनाशः अपि सुनिश्चितः भवति। धर्मे नष्टे सति समस्तं कुलम् अधर्मेण आवृतं भवति इति अत्र। अनन्तरं यदा कुलक्षयः भवति तदा सनातनाः कुलधर्माः नश्यन्ति इति अर्थः। कुलधर्मः नाम अत्र ये ये आचाराः तस्मिन् कुले भवन्ति तेषाम् आचरणां पालनम् अनुसरणं न भवति इति अर्थः अत्र। धर्मः नष्टः यदि भवति अत्र तदानीं सम्पूर्णं कुलमपि अधर्ममपि भवति। अधर्मः यद् जायते अधर्ममयं भवति अत्र इति। अनन्तरम् इत्यनेन किं जायते इत्युक्ते अत्र तस्मिन् कुले यः आचारः आचरणीयः सः आचारः न आचर्यते इति। तदपेक्ष्य अपरः आचारः आचर्यते इति। अर्थात् तद् अपरः आचारः एव अधर्मः इति। अपरः आचारः इत्युक्ते सदाचारः न अनाचार अधर्मः इति तदेव जायते इति। अत्र उत इति अत्र अस्ति किल भवति उत इति अत्र अप्यर्थे इति तद् स्वीक्रियते। प्रथमम् एतद् अस्ति सर्वं कुलम् अपि इति अर्थं भवति। अनन्तरम् अधर्मः भविष्यति इति अन्यः अर्थः अपि अत्र कृत्स्नं नष्टं भवति। कृत्स्नं नष्टं भवति अत्र उत अवशिष्टकुलम् अधर्मः भवति इत्यपि अत्र अर्थः भवति। सर्वे कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत। उमा मुरली भगिनी। राम राम भगिनी। कुलक्षये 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 प्रणश्यन्ति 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 कुलधर्माः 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 सनातनाः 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 धर्मे नष्टे धर्मे नष्टे धर्मे नष्टे कुलं कृत्स्नम् कुलं कृत्स्नम् कुलं कृत्स्नम् अधर्मः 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 अभिभवति उत। अभिभवति उत अभिभवति उत। कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलधर्मा सनातनाः कुलधर्मा सनातनाः धर्मे नष्टे धर्मे नष्टे धर्मे नष्टे कुलं कृत्स्नम् कुलं कृत्स्नम् कुलं कृत्स्नम् अधर्मोऽभि अधर्मोऽभि भवत्युत। भवत्युत भवत्युत। कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलधर्माः सनातनाः कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् धर्मे नष्टे कुलं कृत्स्नम् धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्मोऽभिभवत्युत अधर्मोऽभिभवत्युत। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत
धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत पुरुषक कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत सम्यक् अग्रे भगिनी मालिनी भगिनी सरसिजा भगिनी सरसिजा सुरेश भगिनी कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत एकवारं कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनाः धर्मास् विसर्गस्य सकार इति उक्तवती किल हा, धर्मास् कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अत्र लिखतु यद्यदहं वदामि अत्र धर्मास् अत्र सकार इति सा इति लिखतु अत्र उपरि विसर्गस्य सकार सा इति सर्वे I'll repeat again. द्विवारं वदति वा उक्तवती वा ओके नेक्स्ट उषा सुंदरम भगिनी भगिनी स्क्रीन में नेक्स्ट श्लोकम इज देयर मा सॉरी कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अत्र किञ्चित् दोषं कुलङ् ञकार अस्ति किल अत्र तद् वक्तव्यं धर्मे नष्टे कुलं कृत्स्नम् सम्यक् अत्र भवत्युदा नास्ति तकार अस्ति किल भवत्युत नास्ति भवत्युत एवं भवत्युत विजय सुब्रमण्यन भगिनी कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत सम्यक् पद्मा रंगस्वामी भगिनी प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्मोऽभिभवत्युत
अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः अत्र पदच्छेदः एवमस्ति अधर्माभिभवात् अधर्मः अभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः इति पदच्छेदः अत्र पदार्थः क्षम्यताम् अन्वयम् एवमस्ति कृष्ण अधर्माभिभवात् कुलस्त्रियः प्रदुष्यन्ति वार्ष्णेय स्त्रीषु दुष्टासु वर्णसङ्करः जायते अत्र कृष्ण अपि च वार्ष्णेय द्वयमपि सम्बोधनमस्ति अत्र अनन्तरं पदार्थः एवमस्ति कृष्ण हे माधव इति सम्बोधनम् अधर्माभिभवात् अधर्माक्रमणात् इति कुलस्त्रियः साध्व्यः अत्र कुले स्त्रियः सन्ति किल सा एव साध्व्यः प्रदुष्यन्ति व्यभिचरणं भवति इति वार्ष्णेय कृष्ण अत्र वार्ष्णेय इति नामं वृष्णेः कुलं जायते इति वृष्णेः गोत्रापत्यं पुमान् इति वार्ष्णेय इति वृष्णिकुलसम्भूतः कृष्णः अतः वार्ष्णेय इति नामः कृष्ण इति स्त्रीषु नारीषु दुष्टासु व्यभिचरितासु इति वर्णसङ्करः मिश्रणम् इति भवति अनन्तरं जायते भवति वर्ण अन्यजाति अत्र आगच्छति इति अत्र पदार्थः एवं सारांशं पश्यामः अत्र पूर्वतनश्लोकस्य अग्रिमभागः एतत् श्लोकम् अस्ति अत्र धर्मे नष्टे सति समस्तं कुलम् अधर्मेण आवृतं भवति इति तेन कुलस्त्रीणां दूषणं वर्णसङ्करा च भवेत् यदा धर्मः न भवति कुले यदि कुलस्य क्षयः भवति तदानीं स्त्रियः दुष्टाः भवन्ति तेषां रक्षणं न भवति अतः दुष्टाः भवति ते अतः तासु दुष्टासु वर्णसङ्करः जायते इति दुष्यति इत्यस्य व्यभिचरति इति अर्थमस्ति ताः स्त्रियः धर्मं न आचरन्ति इति अर्थः अत्र ताः न आचरन्ति अथवा रक्षणं नास्ति अतः आचरितुम् अवकाशः न भवति इति अत्र किमर्थम् इत्युक्ते अत्र युद्धः भवति चेत् अत्र कृष्णस्य प्रति उक्तवान् किल अर्जुनः कृष्ण यदि अत्र वयं युद्धं कुर्मः चेत् स्त्रियः वर्णसङ्करः भवति अन्यत् अपि अग्रे पश्यामः अत्र भवति इति उक्तवान् किमर्थम् इत्युक्ते युद्धं कर्तुं न इच्छति अर्जुन अतः अस्तु अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः भगिनी अनुराधा सम्पत् भगिनी सविता नारंग भगिनी अधर्माभिभवात् कृष्ण अहं वदामि भगिनी अहं वदामि भवती अनुवर्तयतु अस्तु वा अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु अधर्माभिभवात् कृष्ण सविता भगिनी
Could you hear what teacher told you? I didn't understand. You can come back, Bhagini. I will call you later because you Okay. don't understand what इदानीं instructions were given. उक्तवन्तः किल भगिनि, इदानीं पर्यन्तं तदेव भवति खलु, अतः भवती अनुवदतु। अधर्माभिभवात् अधर्माभिभवात् कृष्ण प्रदुष्यन् अस्तु। Archana Shashikant Bhagini. Archana Shashikant Bhagini. Hemavati Bhagini. अधर्माभिभवात् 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 कृष्ण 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 प्रदुष्यन्ति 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 कुलस्त्रियः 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 स्त्रीषु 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 दुष्टासु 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 वार्ष्णेय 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 जायते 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 वर्णसङ्करः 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 अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु स्त्रीषु दुष्टासु स्त्रीषु दुष्टासु वार्ष्णेय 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 जायते वर्णसङ्करः जायते वर्णसङ्करः जायते वर्णसङ्करः अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः जायते वर्णसङ्करः जायते वर्णसङ्करः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः Anandavalli Bhagini. अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः अधर्माभिभवात् कृष्ण
प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। भुवना बालाजी भगिनी। राम राम। अधर्माभिभवात् कृष्ण प्रद्युष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। अधर्माभिभवात् कृष्ण प्रद्युष्यन्ति कुलस्त्रियः। प्रद्यु नास्ति, ओन्ली प्रधु। प्रधु, ओके। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। वैदीश्वरन् वेंकटेश्वरन् महोदय। सारी, वेंकटेश्वरन् वैदीश्वरन् महोदय। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। राखी सनोज भगिनी। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः। संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः। पदच्छेदः। संकरः नरकाय एव कुलघ्नानां कुलस्य च पतन्ति पितरः हि येषां लुप्तपिण्डोदकक्रियाः। संस्थपदम् अत्र। अनन्तरम् अन्वयम् अस्ति। संकरः कुलघ्नानां कुलस्य च नरकाय एव भवति येषां पितरः लुप्तपिण्डोदकक्रियाः पतन्ति इति अन्वयम्। पदार्थम् एवम् अस्ति। कुलघ्नानाम्, अत्र कुलघ्न वंशनाशक, कुलघ्नानां वंशनाशकानां संकरः मिश्रणम् इति कुलस्य वंशस्य नरकाय एव नरकलोकाय एव लुप्तपिण्डोदकक्रियाः, अत्र नष्टपिण्ड जलतर्पणाः भवति इति। अत्र एतेषां पितरः पितृदेवताः पतन्ति, अत्र ग्लायन्ति, नरके पतन्ति अत्र अस्ति। अत्र तेषां पितृकार्यं न भवति, तादृशाः पितृ अत्र पितृलोकात् अधः पतति इति अर्थं भवति अत्र। अनन्तरं सारांशम् एवम् अस्ति। अत्र वर्णसङ्कर भवति इति उक्तवान् किल पूर्वतनश्लोके, तदेव अनन्तरम् एवं श्लोकमस्ति। वर्णसङ्करेण किं किं भवति इति। वर्णसङ्कर भवति चेत् वर्णसङ्करेण पिण्डोदकादीनां लोपेन पितरः नरके पतन्ति। अत्र पितृकार्यं न करोति किल, वर्णसङ्करः भवति। वर्णसङ्करः भवति चेत् पितृकार्यं कर्तुं न शक्यते, अतः ते नरके पतन्ति, नरकलोकात् बहिः आगच्छति, अत्र नरके गच्छति इति, स्वर्गलोकात् नरके पतन्ति इति। अनन्तरं वर्णसङ्करः नरकस्य कारणम् एव भवति इति, तेन कुलघातकाः कुलानि च नरकं गच्छति। कुलघातकः अत्र
आगच्छति भवति अनन्तरं नरके गच्छति नरकं गच्छति इति तेषां पितरः पिण्डोदकवञ्चिताः भवन्ति अत्र वर्णसङ्करः भवति नरके गच्छन्ति किल पिण्डोदकः पितरः वञ्चिताः भवन्ति ततश्च ते नरके पतन्ति इति भवति अत्र अनन्तरं तेषां पितृकार्यं न भवति पितृकार्यम् अत्र न भवति कर्तुं न शक्यते अत्र वर्णसङ्करः भवति चेत् तदेव अनन्तरं तादृशाः पितृलोकात् पतति किमर्थम् इत्युक्ते तद् कतॄणां पुत्र वा पौत्र वा अत्र अभावात् दीर्घम् अभवत् तत्र पौत्रादीनाम् अत्र सर्वे अभावः भवति किल तद् अभावात् तेषां पितृकार्यं कर्तुं पुत्रः वा पौत्रः वा न अत्र सन्ति इति ज्ञातव्यम् अत्र अतः अत्र इत्युक्ते अत्र कश्चन धर्मविचाराः अत्र क्रियते इति अत्र सर्वम् अत्र यदि अर्जुनः वदति तद् सर्वं साधुः एव अत्र परन्तु मोहेन सह विपरीतचिन्तनं कृत्वा सः युद्धं न करणीयम् इति समर्थयितुम् एतद् सर्वम् अत्र वदति इदानीं पर्यन्तं यद्यद् कारणं कृतवान् किल तद् सर्वम् अपि मोहेन अत्र समर्थनं करोति अहं युद्धं न करोमि तद् समर्थनम् एव एतद् सर्वं वदति अत्र तद् साधुः परन्तु एवं वर्तते अत्र न युक्तम् अत्र इति कृष्णस्य अभिप्रायः अस्ति अग्रे कृष्ण वदति अनन्तरम् अतः अत्र किं ज्ञातव्यम् इति मोहेन तेन अर्जितं ज्ञानं सर्वं तथैव भवति परन्तु तेनैव ज्ञानेन विपरीत किञ्चित् साधयितुं तत्र मोहस्य प्रभावः भवति इति अस्माभिः ज्ञातव्यम् इति अत्र मोहात् अस्तु संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः रेवती कल्याणरामन् भगिनी राम राम भगिनी संकरः नरकाय एव कुलघ्नानां कुलस्य च पतन्ति पितरः हि येषां लुप्तपिण्डोदकक्रियाः संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः
लुप्तपिण्डोदकक्रियाः संकरो नरकायैव कुलघ्नानाङ्कुलस्य च संकरो नरकायैव कुलघ्नानाङ्कुलस्य च संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः संकरो नरकायैव कुलघ्नानङ्कुलस्य च कुलघ्नानां दीर्घ कुलघ्नानाङ्कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः सौम्या भगिनी संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः श्रीदेवी मेहता भगिनी संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः अत्र सरोजा जीवन भगिनी पतन्ति एव पतन्ति दीर्घमस्तु ओके पतन्ति संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः भगिनी पतन्ति एव अत्र लुप्ता नास्ति लुप्तपिण्डोदक लुप्ता अत्र लुप्ता भवति चेत् तत्र द्वयं भवति किल लुप्ता नास्ति अत्र एक एव वाक्यं समस्तपदं लुप्तपिण्डोदकक्रियाः लुप्तपिण्डोदकक्रिया देविका चंद्रन भगिनी संकरो नरः एव नरका हा नास्ति का संकरो नरकशैव शय्यल्ल न शय्यै या यकार यै यैव संकरो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो येषां पतन्ति पतन्ति न पतन्ति पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः संकरो
शङ्कर नरः यैव संकरो दीर्घ अस्ति किल शङ्करो हा शङ्करो नरः यैव नरः कुल न पश्यतु नरः नरः वा नरः हा वा एतद् नरः नरः इत्युक्ते मनुष्याय भवति मनुष्य इति नरः एतद् नरक नरक स्वर्ग जानाति किल एतद् नरक शङ्करो नरकायैव कुलज्ञानां कुलस्य च दीर्घ नास्ति च एव च इति नास्ति कुलस्य वदन्ति पितरो एतदपि ता खलु तदपि ता ता डबल् ता अस्ति किल अत्र पतन्ति द्वयमपि तकार पतन्ति पितरो येषां नास्ति हे हेच् अपि अस्ति हा हकार यकार हे ओके हेषां पतन्ति पितरो हेषां लुप्तपिण्डो तक्रियः तक्रिय न दक दक का सम्पूर्ण वक्तव्यं तक्रियः दख नास्ति दक एव रस्व पिण्डोदक क्रिया क्रिया अत्र द्वित्वं भवति अत्र पिण्डोदक क्रियाः इति भवति पिण्डोदक क्रियाः प्राक्टिस् करोतु आगच्छति अग्रिमश्लोकम् दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः पदच्छेदः दोषैः एतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माः च शाश्वताः इति पदच्छेदः अन्वयम् एवमस्ति यत्र कुलघ्नानां वर्णसङ्करकारकैः एतैः दोषैः शाश्वताः जातिधर्माः कुलधर्माः च उत्साद्यन्ते इति भवति पदार्थः अत्र कुलघ्नानां वंशनाशकानाम् इति भवति अत्र वर्णसङ्करकारकैः वर्णसङ्कर संकर्य हेतुभिः इति भवति एतैः येभिः दोषैः पापैः शाश्वताः सनातनाः जातिधर्माः वर्णधर्माः कुलधर्माः च वंशधर्माः च उत्साद्यन्ते विनाश्यन्ते इति अर्थं भवति अत्र पदार्थः तात्पर्यम् एवं भवति अत्र किं किम् अस्ति अत्र इत्युक्ते अत्र प्रथमाध्याये तत्र अर्जुनः यदा विषादं प्राप्नोति तदानीं सः मोहेन किं किं वदति अथवा मोहेन कथं तत्र युद्धं त्यक्तव्यम् इत्यस्य समर्थनं करोति इत्येतद् वयं दृष्टवन्तः इदानीं पर्यन्तम् आदौ उभयत्र सेवां पश्यति सः दृष्ट्वा शोकः भवति अर्जुनस्य शोकप्रभावेन सः किं करोति इति तत्र उक्तमस्ति ततः परं अत्र शोकेन सह मूढः भवति तन्नाम महाविष्टः भवति इति अत्र अनन्तरं अत्र तदानीं पुनः मोहेन सः किं चिन्तयति इत्युक्ते अत्र एतद् युद्धं न करणीयं त्यक्तम् इति अतः किमर्थं त्यक्तव्यम् इत्यत्र बहूनि कारणानि उपस्थापयति सः अत्र मोहेन एतद् सर्वं करोति इति ज्ञेयम् अत्र सः तत्र सः धर्मशास्त्रम् एव स्वीकरोति अत्र तद् आधारीकृत्वा एव सर्वाणि कारणानि उपस्थापयति क्लेशः इति पृच्छामः सः अत्र
कः क्लेशः इत्युक्ते अत्र चेत् अत्र प्रथममस्ति सामान्यधर्मः भवति इति, हिंसा न करणीयम् इति। विशेषधर्मः अत्र भवति रक्षणार्थं हिंसाकार्यम् इति। अत्र क्षत्रियस्य धर्मः एव खलु रक्षणार्थम् एव हिंसां करोति, अन्यत् न करोति इति अर्थः अत्र। अनयोः वैरुध्यम् अत्र दृश्यते, अतः मोहेन सह चिन्तयति, सामान्यधर्मं सः अनुसरितुम् इच्छति, तद् धर्मशास्त्र स्वीकृत्य समर्थयति इति ज्ञेयम् अत्र। अत्र पापं भवति पुण्यं न भवति श्रेयः नास्ति इति वदति। ततः परं धर्मशास्त्रं विचारं सः अत्र मित्रद्रोहेण पातकं भवति, अनन्तरं कुलक्षयः अपि भवति, सनातनकुलधर्मः नश्यति, सम्पूर्णकुलम् अधर्मः भवति, अत्र कुलस्त्रियः दुष्टः भवति, अनन्तरं दुष्टः भवति चेत् वर्णसङ्करः भवति, वर्णसङ्करः भवति चेत् कुलज्ञानां नाशः भवति, नरकाय कल्पते इति। पुनः सङ्करः जायते चेत् पितॄणां पिण्डोदकक्रियाः न भवन्ति अत्र, तद् भवति चेत् पितरः नरके पतन्ति अत्र, अनन्तरम् उत्तमलोकं न प्राप्नुवन्ति इति अर्थः अत्र। अधः स्थानम् अथवा अधः लोकं प्राप्नुवन्ति पितरः इति एतद् अर्थः अत्र। एतत् सर्वं पश्यन्तः स्मः अर्जुनः। अतः इदानीम् अत्र कुलं यः नाशयति सः कुलज्ञः अत्र। कुलज्ञम् इत्युक्ते कुलं यः नाशयति सः एव कुलज्ञः इति। कुलं हन्ते अथवा कुलस्य हन्ता इति अर्थं भवति। अत्र जातिधर्माः इति अस्ति किल, अत्र वर्णधर्मः इति अर्थः। अत्र वर्णधर्मः इत्युक्ते जानाति किल, ब्राह्मण क्षत्रिय वैश्य शूद्र इति चतुष्टय वर्णधर्मः अस्ति अत्र, तेषां धर्मः अत्र उच्यते इदानीम् अत्र श्लोके। अत्र कुलधर्माः इत्यनेन अत्र वंशधर्माः इति उच्यन्ते, उत्साद्यन्ते। अत्र कुलधर्माः जातिधर्माः च नश्यन्ते, नाशयति, नाशः भवति इति अर्थः अत्र। अत्र कीदृशाः धर्म इत्युक्ते इमे सनातन शाश्वतधर्माः इति अत्र दोषैः इति भवति। अनन्तरं कीदृशाः दोषाः अयम् इत्युक्ते अयं दोषः वर्णसङ्करः कुर्वन्ति भवन्ति इति अर्थः। तादृशः वर्णसङ्करः कुर्वाणः दोषः एतेषां धर्माणां नाशं करोति इति। पुनः केषां दोषः इत्युक्ते अत्र कुलनाशयन्ति तेषां दोषाः, तेषां धर्मं नाशयन्ति इति अत्र अर्थः भवति इदानीम्। अस्तु, कुलधर्मः अत्र सर्वं भवति चेत् कुलस्य धर्मस्य विनष्टाः अपि भवन्ति इति अर्थमपि अत्र भवति। अस्तु, दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। अत्र रेतैः अग्रे ककार अस्ति, अतः विसर्गस्य अग्रे का भवति चेत् किं भवति, जिह्वामूलीया इति वक्तव्यम् अत्र। विसर्गस्य अनन्तरं ककार खकार ख द्वयं भवति चेत् तद् जिह्वामूलीया इति वक्तव्यम्। अत्र किं भवति, रेतैः अर्ध हकार वक्तव्यं, दोषैरेतैः इति भवति। अस्तु वा? ओके। गीता अण्णादुरै भगिनी। दोषैः एतैः कुलघ्नानां वर्णसङ्करकारकैः विसर्ग अस्ति वा न खलु, समस्तपदं वर्णसङ्करकारकैः उत्साद्यन्ते
उत्स्यात्यन्ते उत्स्यात्यन्ते स्या यकार नास्ति उत्साद्यन्ते उत्सात्यन्ते जातिधर्माः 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 कुलधर्माः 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 च शाश्वताः च शाश्वताः च शाश्वताः दोषैरेतैः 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 कुलघ्नानां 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 वर्णसङ्करकारकैः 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 उत्साद्यन्ते उत्सात्यन्ते उत्सात्यन्ते जातिधर्माः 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 कुलधर्माश्च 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 शाश्वताः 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 दोषैरेतैः कुलघ्नानां दोषैरेथै दोषैरेथै कुलघ्नानां दोषैरेथै कुलघ्नानां वर्णसङ्करकारकैः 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 उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः दोषैरेतैः कुलघ्नानां दोषैरेथै कुलघ्नानां दोषैरेथै कुलघ्नानां वर्णसङ्करकारकैः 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 उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः दोषैरेथै कुलघ्नानां वर्णसङ्करकारकैः दोषैरेथै कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः फुल् श्लोक दोषैरेथै कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः एकवारं
दोषैरेथैकुलघ्नानां वर्णसङ्करकारकैः उत्स्यादन्ते स्या नास्ति उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। सम्यक् प्राक्टिस् सोमवासरे कुर्मः। इदानीं श्लोकं वदामि। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत क्षम्यताम् अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। समापयामः। यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु। धन्यवादाः सर्वेभ्यः।